श्री हरि शरणम। आप सभी को जय श्री राधे, जय श्री कृष्णा। अगर आप कर्मकांड, पूजा मंत्र विधि, स्तोत्र, व्रत कथा व सनातन धर्म से जुड़ी समस्त जानकारी प्राप्त करना चाहते हैं तो इस YouTube चैनल को अभी सब्सक्राइब करें। ओम नमो भगवते वासुदेवाय। श्रीमद्भागवते प्रथम स्कंधे अथैकादशो अध्यायः। सूत उवाच आनर्तान् सा उपव्रज्य स्ववृद्धान् जनपदान् स्वकान् दधमोदरवरं तेषां विषादं समयन्निव। सौच्यकाशे धवलोदरोदरो प्युरोक्रमस्याधरशोणशोणिमा दाध्म्यायमानः करकञ्जसम्पुटे यथाब्जखण्डे कलहंस उत्स्वनः। तमोपसृत्य निनदं जगद्भये भयावहं प्रत्योद्ययुः प्रजाः सर्वा भर्तृदर्शनलालसाः। तत्रोपनीतबलयो रवेर्दीपमिवादृताः आत्मारामं पूर्णकामं निजलाभेन नित्यदा। प्रीत्योत्फुल्लमुखाः प्रोचुर्हर्षगदगदया गिरा पितरं सर्वसुहृदमवितारमिवार्भकाः। नताः स्मते नाथ सदाङ्घ्रिपङ्कजं विरिञ्च वैरिञ्च सुरेन्द्रवन्दितं। परायणं क्षेममिहेच्छतां परं न यत्र कालः प्रभवेत् परः प्रभुः। भवायनस्त्वं भव विश्वभावना त्वमेव माताथ सुहृत्पतिः पिता। त्वं सद्गुरुर्नः परमं च दैवतं यस्यानुवृत्त्या कृतिनो बभूविमा। अहो सनाथा भवता स्म यद्वयं त्रैविष्टपानामपि दूरदर्शनं। प्रेमस्मितस्निग्धनिरीक्षणाननं पश्येम रूपं तव सर्वसौभगं। यरहम्बुजाक्षा पशसारभो भवान् कुरोन्मधोन्वाथ सुहृद्दृक्षया। तत्राब्धकोटिप्रतिमाक्षणो भवेत् रविं विनाक्ष्णोरिव नस्तवाच्युत। इति चोदीरिता वाचः प्रजानां भक्तवत्सलः। शृण्वमानोऽनुग्रहं दृष्ट्या वितन्वन् प्रविशत्पुरीं। मधुभोजदशारहारः कुकुरान्धकवृष्णिभिः आत्मतुल्यबलैर्गुप्तां नागैर्भोगवतीमिव। सर्वर्तु सर्वविभव पुण्यवृक्षलताश्रमैः उद्यानोपवनारामैर्वृतपद्माकरश्रियं। गोपुरद्वारमार्गेषु कृतकौतुकतोरणां चित्रध्वजपताकाग्रैरन्तः प्रतिहतात्पां। सम्मार्जित महामार्ग रथ्यापणकचत्वरां सिक्तां गन्धजलैरुक्तां फलपुष्पाक्षताङ्कुरैः। द्वारि द्वारि गृहाणां च दध्यक्षतफलेक्षुभिः अलङ्कृतां पूर्णकुम्भैर्बलिभिर्धूपदीपकैः। निशम्य प्रेष्ठमायान्तं वासुदेवो महामनाः अक्रूरश्चोग्रसेनश्च रामश्चाद्भुतविक्रमः। प्रद्युम्नश्चारुदेष्णश्च साम्बो जाम्बवती सुतः। प्रहर्षवेगोच्छ्वसितशयनासनभोजनाः वारणेन्द्रं पुरस्कृत्य ब्राह्मणैः ससुमङ्गलैः। शङ्खतुर्यनिनादेन ब्रह्मघोषेण चादृताः प्रत्युजगमो रथैर्हृष्टाः प्रणयागतसाध्वसाः। वारमुख्याश्च शतशो यानैस्तद्दर्शनोत्सुकाः लसत्कुण्डलनिरभात कपोलवदनश्रियः। नटनर्तकगन्धर्वाः सूतमागधवन्दिनः गायन्ति चोत्तमश्लोका चरितान्यद्भुतानि च।
भगवांस्तत्र बन्धूनां पौराणामनुवर्तिनां यथा विद्योपसंगम्य सर्वेषां मानमादधे प्रहवाभिवधावादनाश्लेष करस्पर्शस्मितेक्षणैः आश्वास्य चाश्वपाकेभ्यो वरैश्चाभिमतैर्विभुः स्वयं च गुरुभिर्विप्रैः सदारैस्तविरैरपि आशीर्भिर्युज्यमानो नैर्वन्दिभिश्चाभिषत्पुरं राजमार्गं गते कृष्णे द्वारकायाः कुलस्त्रियः हर्मण्यारुरुहुर्विप्र तदीक्षणमहोत्सवाः नित्यं निरीक्षमाणानां यदपि द्वारकौकशां नैव तृप्यन्ति हीदृशः श्रियो धामाङ्गमच्युतं श्रियो निवासो यस्योरः पानपात्रं मुखं दृशां बाहवो लोकपालानां सारङ्गाणां पदाम्बुजं सितात्पत्राब्जनरैरुपस्कृतः प्रसूनवर्षैरभिवर्षितः पथि पिशङ्गवासा वनमालया बभौ घनो यथार्कोडुपचापवैद्युतैः प्रविष्टस्तु गृहं पित्रोः परिष्वक्तः स्वमातृभिः ववन्दे शिरसा सप्त देवकी प्रमुखा मुदा ताः पुत्रमङ्कमारोप्य स्नेहस्नुतपयोधराः हर्षविह्वललितात्मानः शिशिचुर्नेत्रजैर्जलैः अथाविशत स्वभवनं सर्वकाममनुत्तमं प्रसादाय त्रिपत्नीनां सहस्राणि च षोडश पत्न्यः पतिं प्रोष्य गृहानुपागतं विलोकसञ्जातमनो महोत्सवाः ओत्तस्थुरारात सहसा सनाशयात् साकं व्रतैर्विव्रीडितलोचनाननाः तमात्मजैर्दृष्टिभिरन्तरात्मना दुरन्तभावाः परिरेभिरे पतिं निरुद्धमप्यास्त्रवदम्बुनेत्रयोर्विलज्जतीनां रघुवर्यवैक्लवात् यद्यप्यसौ पार्श्वगतो रहो गतस्तथापि तस्याङ्घ्रियुगं नभं नभं पदे पदे काविरमेत तत्पदात् चलापि यच्छीर्ण जहाति करहिचित् एवं नृपाणां चितभारजन्मना मक्षौहिणीभिः परिवृत्त तेजसां विधाय वैरं श्वसनो यथानलं मिथो वधेनोपरतो निरायुधः स एष नरलोकेऽस्मिन् नवतीर्णः स्वमायया रेमे श्रीरत्नकूटस्थो भगवान् प्राकृतो यथा उद्दामभावापि सुनामलवग्लुहाशा व्रीडावलोकनिहतो मदनोऽपि आशां सम्मुह्य चापमजहात् प्रमदोत्तमास्ता यस्येन्द्रियं विमतितुं कुहकैर्न शेकुः तमयं मन्यते लोको ह्यसङ्गमपि सङ्गिनम् आत्मौपम्येन मनुजं व्यापृण्वानं यतो बुधः एतदीशनमीशस्य प्रकृतिस्थोऽपि तद्गुणैः न युज्यते सदात्मस्थैर्यथा बुद्धिस्तदाश्रया एतदीशनमीशस्य प्रकृतिस्थोऽपि तद्गुणैः न युज्यते सदात्मस्थैर्यथा बुद्धिस्तदाश्रया तं मे निरे बलामूढाः स्त्रैणं चानुव्रतं रहः अप्रमाणा विदो भर्तुरीश्वरं मतयो यथा। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषीयोपाख्याने श्रीकृष्णद्वारका प्रवेशो नाम एकादशोस्तवः। श्रीकृष्णाचरणकमलार्पणमस्तु। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः।